ओम सुमंगलीरे मधुरिमागुं समेतपस्य अर्चत प्राच्यत प्रियमेधासो अर्चत अर्चन्द पुत्रका पुत्रपूर्णदृष्टर्चत तदंगा वेदाशीर्वचनं करेश्वरः प्रेता भूतायुर्यादाज्यमनवहं अशयस्ते श्रेयः पुत्राश्रयं देवता पद्माक्षीपद्मसंभवे ब्रह्माणां लभाम्यहम् अश्वदाय चोदाय संभवे ब्रह्माणां लभाम्यहम् अश्वदाय चोदाय धनधायै महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् हस्रस्याजामि गोरथम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम् चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीम् चंद्र सूर्याग्नि सर्वाय वगेदो भव विष्णुर्वश्रेयान् भव ब्रह्म आयुरायुर्भव आयुरायुर्भव धान्यं धनं वशं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः दिग्विजयाभिवृद्धिद्वारा अत्युन्नत पुरस्कार स्वीकार योग्यता सिद्धिरस्तु अखंड लक्ष्मी निवास योग्यता सिद्धिद्वारा राजद्वारे राजमुखे सर्वदा दिग्विजय प्राप्ति दुर्गा मल्लेश्वर स्वामी देवता परिपूर्ण अनुग्रह सिद्धिद्वारा यजमानस्य दंपत्योः शीघ्रमेव कन्यादानस्य संकल्प सिद्धिरस्तु।